हरि बोला हरि हरि बोला हरि हरि बोला पश्यन्तात्मानवस्थितौ जग्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः गदादित्वं गतं तेजो जगद्भासयतेऽखिलो यच्छन्दामसि यच्चाग्नो तत्तेजो विद्धि मामगौ कामाविश्वच भूतानि धारयादहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपकोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेद चाहो द्वावैमो पुरुषो